ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ శ్రీ గణపతి మంత్రావళి స్తోత్రం గం గణపతియే నమ ప్రథమ గణనాయకుడు ఆ విఘ్నేశ్వరుడు అన్న సంగతి మనందరికీ తెలుసు ఏ శుభకార్యంలోనైనా మొదటగా గణపతి పూజ చేయాలి విఘ్న నివారణాల కోసమే కాకుండా శ్రీ గణపతి ప్రార్థన లేదా పూజ సర్వాభిష్టాలను సిద్ధింపజేస్తుంది ఎంతో మహిమాన్వితమైన ఈ గణపతి మంత్రాక్షరావళి స్తోత్రాన్ని పఠించిన లేదా విన్న మహా సౌభాగ్య వృద్ధి జరుగుతుంది కష్ట సాధ్యమైన పనులన్నీ సులభంగా నెరవేరుతాయి దారిద్ర్యం తొలగిపోతుంది కోరిన కోరికలన్నీ తీరుతాయని కూడా స్వయంగా శివుడే తెలిపాడు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు పాత్రలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ గణపతి మంత్రాక్షరావళి స్తోత్రం శ్రీదేవ్యువాచ వాచ వినా తపో వినా ధ్యానం వినా హోమం వినా జపం అనాయాసేన విఘ్నేశ ప్రేణనం వదమే ప్రభో महेश्वर उवाच मन्त्राक्षरावलिस्तोत्रं महासौभाग्यवर्धनं दुर्लभं दुष्टमनसां सुलभं शुद्धचेतसां महागणपतिप्रीतिप्रतिपादकमञ्जसा कथयामि घनश्रोणीकर्णाभ्यामवतंसया ओङ्कारवलयाकारम् अक्षकल्लोलमालिकम् ऐक्षवं चेतसा वन्दे सिन्धुं श्रीमन्तमिक्षु जलदेहे, अन्तरभ्युदतं नमः मणिद्वीपं महाकारं महाकल्पं महोदयं ह्रीप्रदेन महाधाम्ना धाम्ना मीषे विवारके कल्पोद्यानस्थितं वन्दे भास्वन्तं मणिमण्डपम् क्लीबस्यापि स्मरोन्मादकारिशृङ्गारशालिनी तन्मध्ये गणनाथश्च मणिसिंहासनं भजे ग्लौ कलाभिरिवाचाभिस्त्रीव्रादिनवशक्तिभिः जुष्टं लिपिमयं पद्मं धर्माद्याश्रयमाश्रये गम्भीरमिव तत्राब्धिं वसन्तं त्रश्रमण्डले उत्सङ्गगतलक्ष्मीकं बुद्ध्यतिग्मांशुपाटलं गदेक्षुकार्मुकरुजाचक्राम्बुजगुणोत्पलैः व्रीह्यग्रनिजदन्ताग्रकलसीमातुलङ्गकैः नषष्टवर्णवाच्यस्या दारिद्रश्यविभञ्जकैः एतैरेकादशकरान् अलङ्कुर्वाणमुन्मदम् परानन्दमयं भक्तप्रत्यूहव्यूहनाशनं परमार्थप्रबोधाब्धिं पश्यामि गणनायकम् तत्पुरः प्रस्फुरद्बिल्वमूलपीठसमाश्रयौ रमा रमेशौ विमृशाम्यशेषशुभदायकौ येन दक्षिणभागस्तन्यग्रोधतलमाश्रितम् साकल्पं सायुधं वन्दे तं साम्बं परमेश्वरं वरसम्भोगरुचिरौ पश्चिमे पिप्पलाशयौ रमणीयतरौ वन्दे रतिपुष्पशिलीमुखौ रममाणौ गणेशान्नोत्तरदिग्फलिनीतले भूभूधरावुधाराभौ भजे भुवनपालकौ वलमानवपुज्योतिः कडारितककुप्तटीः हृदयाद्यङ्गषड्दे वीरङ्गरक्षाकृते भजे रथकाण्डरुचिज्योत्स्नाकाशगण्डप्सवन्मदं रुद्ध्याश्लेषकृतामोदमामोदं देवमाश्रये दलत्कपोलविगलन्मदधारावलाहकम् समृद्धितटिदाश्लिष्टं प्रमोदं हृदि भावये स कान्तिं कान्तिलतिकापरिरब्धतनुं भजे भुजप्रकाण्डसच्चायं सुमुखं कल्पपादपं वन्दे तुन्दिलमिन्धानं चन्द्रकन्दलशीतलं दुर्मुखं मदनावत्या निर्मितालिङ्गनामृतम् जम्भवैरीकृताभ्यक्षौ जगदभ्युदयप्रदौ अहं मदद्रवा विघ्नौ हतये त्वेन सांश्रये नवशृङ्गारुचिरौ नमः सर्वसुरासुरौ द्राविणीविघ्नकर्तारौ द्राव एतां दरिद्रतां मौक्तिकासारं भक्तिशालिनाम् वसुधारा शङ्खनिधिवाक्पुष्पाञ्जलिभिः स्तुमहा वर्षन्तौ रत्नवर्षेण वलद्बालातपत्विषौ वरदौ नमतां वन्दे वसुधा पद्मशेवधी शमिताधिमहाव्याधिः सान्द्रानन्दकरम्बिताः ब्राह्म्यादिः कलये शक्तिः शक्तिनामभिवृद्धये मामवन्तमहेन्द्राद्यादिक्पालादर्पशालिनः सन्नताः श्रीगणाधीशं सवाहायुधशक्तयः नवीनपल्लवच्छायादायधव पुनरुज्ज्वलं मेधस्वि कटकोटरं यजमानतनं यागरूपिणं यज्ञपूरुषम् यमं यमवतामच्यं यत्नभाजा मधुर्लभं स्वारस्य परमानन्दस्वरूपं स्वयमुद्गतं स्वयं वेद्यं स्वयं शक्तं स्वयं कृत्यत्रयाकरं हारकेयूरमुकुटकनकाङ्गदकुण्डलैः अलङ्कृतं च विज्ञानं हर्तारं देवमाशये मन्त्राक्षरावलीस्तोत्रं कथितं तव सुन्दरी समस्तमीप्सितं तैना सम्पादय शिवे शिवम् इति श्रीगणपतिमन्त्राक्षरावलीस्तोत्रं यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवालम्बोदर नमोऽस्तु ते सर्वं श्रीशिवार्पणमस्तु